ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्यथ वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे 38 पाठः गतपाठः प्रवृत्तः। अस्मिन् 38 पाठे आदौ तावत् कृत्यानां कर्तरि वा इति सूत्रे वयं विचारं कृतवन्तः। तत्र प्रत्युदाहरणे उक्तं यत् कर्तरि इति कुतः उच्यते। कर्तरि यदि नोच्येत तर्हि तत्र कर्मणि अपि षष्ठीविकल्पः स्यात्। तेन गेयः माणवकः साम्नाम् इत्यत्र साम्नाम् इत्यत्र तृतीया विभक्तिः अपि श्रूयेत। अनिष्टः प्रयोगः स्यात्। तत्र भव्यगेयप्रवचनीय इत्यादि सूत्रद्वारा कर्तरि यद्विधानात् अनभिहितं कर्म भवति इत्युक्तम्। अतः कर्मणि तत्र अनभिहितं कर्म भवति। अतः तस्मिन् कर्मणि तत्र षष्ठीविभक्तेः विकल्पः न भवति। यद् कर्तरि विहितं भवति तद् षष्ठी तु तत्र यत् प्रत्ययः कर्तरि विहितः भवति कर्ता माणवकः तत्र वर्तते इति दृष्टम्। तर्हि अनभिहितत्वात् सामन् शब्दात् षष्ठीविभक्तिस्तु भवत्येव। कर्तरिति यदि नोच्येत तर्हि अत्रापि षष्ठीविकल्पः स्यात् इति पठितम्। अत्र योगविभागः दृष्टः, योगविभागप्रयोजनं दृष्टं। यत् उभयप्राप्तौ इति तत्र नाम कृत्यानाम् इति एकं सूत्रं क्रियते। उभयप्राप्तौ कर्मणि इति न इति च तत्र अनुवर्तते। ततः नेतव्याः वृजङ्गावः कृष्णेन इत्यादयः प्रयोगाः अपि सिद्ध्यन्ति। ततः द्वितीयः कर्तरि वा इति सूत्रं क्रियते। तस्य तु अर्थः यः कृतः सः एव भवति। नाम नेतव्यः वृजङ्गावः इत्यत्र अनिष्टता न स्यात्। तदर्थं प्रकृते अयं सूत्रारम्भः कृतः इत्युक्तम्। ततः अनन्तरं तत्र अग्रे सूत्रं पठितम् अस्माभिः तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्याम् इति। तत्र तुल्यार्थैः योगे तृतीया वा स्यात्, षष्ठी पक्षे षष्ठी अपि भवति इति सूत्रस्य अर्थः दृष्टः। तुल्यः सदृशः समो वा कृष्णस्य कृष्णेन वा इति उदाहरणं दृष्टं। प्रत्युदाहरणे तु तुला उपमा वा कृष्णस्य नास्ति इति दृष्टं। तदनन्तरं चतुर्थी चाशिष्य आयुष्यमद्रभद्रकुटुम्बसुखार्थहितैः इति सूत्रं पठितम्। एतदर्थैः योगे चतुर्थी वा स्यात्, पक्षे षष्ठी इति अर्थः दृष्टः। आशिषि तत्र उदाहरणानि दृष्टानि। आयुष्यं चिरञ्जीवितं कृष्णाय कृष्णस्य वा भूयात्, एवं मद्रं भद्रं कुशलं निरामयं सुखं शम्, अर्थः प्रयोजनं हितं पथ्यं च भूयात्। प्रत्युदाहरणं दृष्टं। देवदत्तस्य आयुष्यमस्ति। व्याख्यानात् सर्वत्रापि अत्र अर्थग्रहणं भवति। मद्रभद्रयोः पर्यायस्त्वात् तु अन्यतरः न पठनीयः इति ग्रन्थकारेण उक्तम्। ततः तत्र अग्रे सूत्रं पठितम् अस्माभिः आधारोऽधिकरणम् इति। तस्य अर्थः दृष्टः। कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः
कारकम् अधिकरणसंज्ञः स्यात् इति। ततः सप्तम्यधिकरणे च नाम अधिकरणे सप्तमी विभक्तिः भवति इति एतदर्थं सप्तमी विभक्तिविधायकमिदं सूत्रं पठितम्। चात् नाम चकारग्रहणसामर्थ्यात् दूरान्तिकार्थेभ्यः शब्देभ्यः अपि सप्तमी विभक्तिः भवति। आधारः त्रिविधः भवति इत्युक्तम्। औपश्लेषिकः, वैषयिकः, अभिव्यापकः च। तत्र कटे आस्ते स्थाल्यां पचति इति औपश्लेषिकस्य आधारस्य उदाहरणद्वयं दृष्टं। मोक्षे इच्छा अस्ति इति अभिव्यापकस्य आधारस्य उदाहरणं दृष्टं। सर्वस्मिन् आत्मा अस्ति इति मोक्षे इच्छा अस्ति इति वैषयिकस्य आधारस्य उदाहरणं दृष्टं। मोक्षे इच्छा अस्ति इति अभिव्यापकस्य आधारस्य उदाहरणं दृष्टं। ततः वनस्य दूरे अन्तिके वा इति नाम दूरान्तिकार्थवाचकात् शब्दादपि तत्र सप्तमी विभक्तिः भवति। शब्दात् सप्तमी विभक्तिः अपि भवति इति। ततः आहत्य अत्र चतस्रः विभक्तयः फलिताः भवन्ति। दूरान्तिकार्थेभ्यः द्वितीया च इति यत् पूर्वं पठितम् इति विभक्तित्रयेण सह चतस्रः अत्र विभक्तयः फलिताः इति पठितम्। नाम द्वितीया, पञ्चमी, तृतीया, सप्तमी इमाः विभक्तयः अत्र भवन्ति। ततः सप्तम्यधिकरणे इति सूत्रस्य व्याख्यायां आधारोधिकरणम् इत्यत्र यः त्रिविधः आधारः उक्तः तत्सम्बद्धा चर्चा काचित् व्याख्यात्र आरब्धा आसीत्। तत्र का सा चर्चा, तां चर्चाम् एकवारं पठित्वा पुनः वयम् अग्रे गमिष्यामः। तत्र उक्तं यत् वस्तुतस्तु उपसमीपे श्लेषः सम्बन्धः तत्कृतम् औपश्लेषिकम् इति व्युत्पत्त्या सामीपिकम् एव आधारत्वम् औपश्लेषिकम्। अतएव अधिकरणं नाम त्रिप्रकारकं व्यापकम् औपश्लेषिकं वैषयिकमिति। शब्दस्य तु शब्देन कोऽन्यः अभिसम्बन्धः भवितुम् अर्हति अन्यतः उपश्लेषात्। इको एणचि अच्युपश्लिष्टस्य इति संहितायाम् इत्यत्र भाष्यं संगच्छते। अचि उपश्लिष्टस्य अच अर्थात् अच् समीपोच्चारितस्य इत्यर्थः इति कैयटः। अतएव मासे अतिक्रान्ते दीयते इत्यत्र मासे औपश्लेषिकम् अधिकरणमादाय अधिकरणमिति तत्र च दीयते कार्यं भवति इति भाष्यं संगच्छते। अतएव च तदस्मिन् अधिकमिति दशान्ताड्डः इत्यत्र एकादशमासाः अधिकाः अस्मिन् कार्षापणशते इत्यत्र अधिकानाम् एकादशानां कथं शतम् अधिकरणमित्याक्षिप्य व्यापकवैषयिक अधिकरण असम्भवात् औपश्लेषिकम् अधिकरणं विज्ञायते इति भाष्यं संगच्छते। नाम तत्र उपश्लेषशब्दस्य विशिष्टः अर्थः उच्यमानः वर्तते। नाम उप नाम समीपे, श्लेषः नाम सम्बन्धः। अतः सामीपिकम् आधारत्वम् औपश्लेषिकम् इति उच्यमानं वर्तते, इति प्रतिपाद्यमानं वर्तते विविधैः प्रमाणैः। पूर्वं तु किञ्चित् भिन्नरीत्या उपश्लेषः संयोगात् सम्बन्धः इत्युक्तं, परन्तु अन्येषामपि उदाहरणानां मध्ये सिद्ध्यर्थं नाम सप्तमी सिद्ध्यर्थम् अथवा अधिकरणत्वसिद्ध्यर्थम् एवम् अर्थान्तरं स्वीक्रियते। तेन इको एणचि इत्यत्र कोऽपि पृच्छति यदि अचि कथं सप्तमी इति चेत् अत्र कीदृशः उपश्लेषः, अत्र कीदृशः संयोगात् सम्बन्धः इति चेत् तत्र एवं व्याख्यान्तरमपि वर्तते। उपार्थात् समीपे श्लेषः अर्थात् सम्बन्धः इति एतावत्पर्यन्तश्च भागः व्याख्यायाः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे कारकप्रकरणस्यास्य 36 पाठः
सम्पन्नः अभूत्। अधुना तावत् कारकप्रकरणस्य अस्य अस्माकं क्रमे 37 पाठः आरब्धो भवति। अस्मिन् पाठे तदेव वयं नाम औपश्लेषिकमधिकरणं नाम सामीपिकम् एव अधिकरणं, सामीपिकम् एव आधारत्वम् औपश्लेषिकम् अत्र विवक्षितं वर्तते इति एतस्मिन् विषये उदग्रन्थस्थाः ये विचाराः उच्यमानाः सन्ति तान् विचारान् पठित्वा अग्रे गमिष्यामः। कथयति अग्रे व्याख्याता एवञ्च कटे आस्ते इत्यादौ औपश्लेषिकाधारोदाहरणं मूलोक्तम् अनुपपन्नम् एव उक्तभाष्यविरोधात् खलु। यतोहि सामीपिकम् आधारत्वम् औपश्लेषिकं भवति तर्हि कथं कटे आस्ते इत्यादीनां निर्वाहः भवेत्। कथयति एवञ्च कटे आस्ते इत्यादौ एकदेशव्याप्त्या गौणम् अभिव्यापकाधारत्वम्। अत्र गौणम् अभिव्यापकाधार नाम अभिव्यापकाधारत्वम् अत्र गौणत्वेन तिष्ठति, अत्र औपश्लेषिकत्वं नास्ति इति प्रतिपाद्यते। कथयति सर्वावयवव्याप्तिकृताधिकरणत्वमेव मुख्यम्। वैषयिकम् औपश्लेषिकं च गौणम् इत्यर्थस्य भाष्यसम्मतत्वात्। अतएव स्वरितेनाधिकारः इति सूत्रे साधकतमं करणम् इति सूत्रे च भाष्ये अधिकरणमाचार्यः किं मन्यते, यत्र कृत्स्नम् आधारात्मा व्याप्तो भवति तर्हि यहैव सप्तमी स्यात्। तिलेषु तैलं दध्निसर्पिः इति गङ्गायां घोषः कूपे गर्गकुलम् इत्यत्र तु न स्यात्। मुख्ये एव कार्ये सम्प्रत्ययात् इत्याशङ्क्य स्वरितेनाधिकं कार्यं भवतीति वचनात् तमग्रहणाच्च न दोषः इति समाहितम्। भाष्ये तस्य समाधानान्तरम् उक्तं वर्तते। एवञ्च कटे आस्ते गङ्गायां घोषः इत्यादौ गौणमपि अधिकरणं सप्तम्यर्थ एव। यदि तु गङ्गायां घोषः इत्यादौ सामीपिकम् अधिकरणत्वं न विवक्ष्यते तदा लक्षणा इति बोध्यं। विस्तरस्तु शब्देन्दुशेखरे द्रष्टव्यः। एवं खलु इति उदग्रन्थस्थाः केचन विचाराः अत्र कृताः। इदानीम् अग्रे वार्तिकम् अस्ति। वार्तिकम् अस्माभिः पठनीयं वर्तते। तत्र व्याख्याता कथयति तस्येन् विषयस्येति मूले पश्यामः यदि इत्थं भवति वार्तिकं तस्येन् विषयस्य कर्मण्युपसङ्ख्यानम् इत्यस्ति। तत्र तस्य इति षष्ठ्यन्तं पदं भवति। इन् विषयस्य इत्यपि षष्ठ्यन्तं पदं भवति। कर्मणि सप्तम्यन्तम् उपसङ्ख्यानमिति प्रथमान्तम्। तत्र कोऽर्थः वार्तिकस्य अर्थः द्रष्टव्यः। क्तप्रत्ययान्तशब्दः भवति खलु यः, सः क्तप्रत्ययान्तशब्दः इन् प्रत्ययविषयः भवति। यदि इन् प्रत्ययस्यापि विषयत्वेन सह यदि भवति, कः सः क्तप्रत्ययान्तशब्दः, तदा तस्य कर्मणि सप्तमी विभक्तिः भवति। कर्मणि सप्तमी विभक्तेः अयं प्रत्ययो भवति। इतोपि सरलतया यदि कथयामि तर्हि क्तप्रत्ययान्तात् इनि प्रत्ययः यदि विशेषेण क्वचित् विहितः भवति तद्धितादिषु तद् अचिरेण ज्ञास्यते। तर्हि तादृशस्य कर्मणः तादृशक्तप्रत्ययान्तस्य कर्मणि सप्तमी विभक्तिः उच्यते इति वार्तिकस्य अर्थः। उदाहरणम् अवलोकयिष्यते। अधीति व्याकरणे इति उदाहरणं पठिष्यते। व्याख्याता किं कथयति तदेकवारं पश्यामः।
न च कृतपूर्वीकटम् इत्यत्रापि सप्तमी शङ्क्या। एवं खलु। इन् प्रत्ययान्तः यः क्तप्रत्ययान्तः कृतपूर्वीकटम्, अत्र कृत इति क्तान्तं वर्तते। पुनः अत्र इन् प्रत्ययो इनि इति प्रत्ययो वर्तते। पूर्वादिनीति पूर्वं पठितं खलु अस्माभिः। इन् प्रत्ययान्तः यः क्तप्रत्ययान्तः तस्य कर्मणीत्यर्थः अभ्युपगमात्। नाम अर्थः कः, वार्तिकस्य अर्थः कः, तमर्थं कथयन्नस्ति अत्र। किम् इन् प्रत्ययान्तः यः क्तप्रत्ययान्तः तस्य कर्मणि, नाम तादृशः इन् प्रत्ययान्तः शब्दः, तादृशः क्तप्रत्ययान्तः शब्दः, यः क्तप्रत्ययान्तशब्दः इन् प्रत्ययान्तः भवति। इतोपि सरलतया कथयामि चेत्, कस्माच्चित् क्तप्रत्ययान्तात् शब्दात् यदि इन् प्रत्ययः कृतः भवति तर्हि तादृशस्य क्तप्रत्ययान्तस्य शब्दस्य यत् कर्म भवति तत्कर्मणि सप्तमी विभक्तिः, तत्कर्मणि सप्तमी विभक्तिः भवति। कृतपूर्वी इत्यत्र तु तथा नास्ति। क्तान्तं यद् वर्तते तद् वर्तते कृता इति एतावान् भागः। इन्नन्तं यद् वर्तते तद् वर्तते कृतपूर्विन् इति एतावन्तः भागः। क्तान्तम् अत्र इन्नन्तं नास्ति। कृतपूर्व इति शब्दः इन्नन्तः वर्तते, अथवा कृतपूर्विन् इति शब्दः इन्नन्तः वर्तते। अयं भेदः अत्र जागरूकतया ग्राह्यः। एवं खलु। इन् प्रत्ययान्तः यः क्तप्रत्ययान्तः तस्य कर्मणि इत्यर्थः अभ्युपगमात्। अतः कृतपूर्वी इत्यत्र तु एषा व्यवस्था न चिन्तनीया, दुष्टं व्याख्यानं तत्। अन्यथा कृतपूर्वी कटे इति अनिष्टं रूपं भवति। सम्यक् कथयति कर्तरीनीरिति, कर्तरीनिरिति, नाम कर्तरि इनिः इति मूले पश्यन्तु। अधीतम् अनेन इति विग्रहे इष्टादिभ्यश्च इति कर्तरि इनिः। व्याख्याता कथयति भावक्तान्तात्, अधि उपसर्ग ईङ् धातोः क्तप्रत्ययः विधीयते। क्तान्तः सः भावे क्तप्रत्ययान्तः तत्र प्रत्ययः तत्र विहितः अस्ति। भावक्तान्तात् अधीतशब्दात् कर्तरि इनि प्रत्यये कृते अधीति इत्यस्य अधीतवान् इत्यर्थः पर्यवस्यति। एवं खलु। अधीतशब्दात् इनि प्रत्ययः क्रियते केन? सूत्रमूले उक्तमस्ति खलु इष्टादिभ्यश्च, तद्धितेषु पठिष्यते। एतेन कर्तरि इनि प्रत्यये कृते अधीति इत्यस्य, नाम अधीत इनि इत्यस्य इन् अवशिष्यते, इकारः उच्चारणार्थः। अधीत इन् यस्येति चेत्यनेन तकारोत्तरवर्जनः अकारस्य लोपः भवति। अधीत् इन्, अधीतिन् इति शब्दः भवति। इन्नन्ताः शब्दाः शब्दाधिकारे यथा साधिताः तद्वदत्रापि सिद्धिः भवति। अधीति इति सिद्ध्यति। अधीति इत्यस्य अधीतवान् इत्यर्थः पर्यवस्यति। किम् अधीतवान् इति कर्मविशेषजिज्ञासायां व्याकरणम् अध्ययने कर्मत्वेन अन्वेति। व्याकरणम् अधीतवान् तर्हि व्याकरणं तत्र कर्मरूपं वर्तते। तच्च व्याकरणकर्मत्वं न केनापि अभिहितम् इति पूर्वकृतिकटम् इतिवत् द्वितीयायां प्राप्तायाम् अनेन सप्तमी इति भावः। अनेन वार्तिकेन सप्तमी विभक्तिः भवति। अतः अधीति व्याकरणे, नाम व्याकरणम् अधीतवान् इति अर्थः भवति। बहुवचनेपि प्रयोक्तुं शक्यते। अधीतिनः व्याकरणे अथवा अधीतिनं व्याकरणे इति द्विवचनत्वेन अपि प्रयोक्तुं शक्यम्। समीचीनम्।
कश्चन व्याकरणद्वयम् अधीतवान् तर्हि अधीति व्याकरणयोः शाकटायनमपि अधीतवान् इति एवं खलु। कश्चन बहूनि अथवा त्रीणि व्याकरणानि अधीतवान् अधीति व्याकरणेषु इत्यपि प्रयोक्तुं शक्यते। एवम् अथवा तदेव अधीति यः वर्तते, अधीतवान् यः वर्तते सः नाम अधीतवतः यदि द्वित्व अथवा बहुत्वविवक्षा अस्ति अधीतवत् शब्दात् अधीतिन् इति शब्दात् तदा अधीतिनौ अधीतिनः इति उक्तमेव। एवमपि शक्यम् इति कश्चन विशेषः अत्र वार्तिके अस्माभिः दृष्टः। अग्रे वार्तिकमस्ति साध्वसाधुप्रयोगे च इति। कोऽर्थः? प्रकृतिसप्तमी अनुवर्तते सप्तम्यधिकरणे च। साधु अपि च असाधु इति अनयोः शब्दयोः प्रयोगे सत्यपि तत्र यस्मिन् साधुतायाः असाधुतायाः वा प्रदर्शनं क्रियते तस्मिन् सप्तमी विभक्तिः भवति अथवा तस्मात् सप्तमी विभक्तिः भवति। कथयति हितकारी व्याख्याता किं कथयति सप्तमी वक्तव्या इति शेषः नाम साधु अपि च असाधु इति शब्दप्रयोगे सप्तमी विभक्तिः भवति इति सरलार्थः। साधुरिति साधुः कृष्णो मातरि असाधुर्मातुले मातुरितु सः साधुः नाम उत्तमः। एवं खलु। मातुलः कः? कंसः। सः तु दुष्टः आसीत् खलु, तस्य तु हननमेव कृतवान् सः। कथयति हितकारी इत्यर्थः, असाधुरिति अहितकारी इत्यर्थः। उभयत्र शेषषष्ठ्यपवादः, शेषषष्ठ्याः अपवादः अयं भवति। कथयति साधुनिपुणाभ्यामर्चायां सप्तम्यप्रदेः इति पठिष्यते इत्येव सिद्धे यः साधुग्रहणम् अनर्चार्थम् इति कथयति। तत्र किमुक्तं साधुनिपुणाभ्याम् अर्चायां, अर्चार्थः गम्यमानः भवति। अत्र अर्चाविषयः नास्ति, सामान्येन कथनमुच्यते। यथा साधुर्भृत्यो राजुनि, साधुर्भृत्यः राजनि इह तत्त्वकथने तात्पर्यम्। साधुनिपुणाभ्याम् इत्यत्र साधुग्रहणस्य प्रयोजनं वक्ष्यते, तद् अग्रे वक्ष्यते इति भावः। साधुर्भृत्यो राजनि अर्थात् तदेव अयं भृत्यः सेवकः यः वर्तते सः राजनि साधुः वर्तते, नाम तत्र अर्चाविषयः वर्तते। वस्तुतः तत्र अर्चाविषयः, अत्र तु तथा नास्ति। साधुः कृष्णः मातरि असाधुर्मातले मातुले, अत्र तु सामान्यतया कश्चन विषयः, कृष्णस्य विषयः कश्चन उच्यते। अत्र अर्चाविषयः, अर्चाविषयविशेषः नास्ति इति भावः। सम्यक्। इदानीम् अग्रे वार्तिकं पठनीयं। वार्तिकमित्थं वर्तते निमित्तात् कर्मयोगे इति। निमित्तात् इति पञ्चमी विभक्तिः भवति, पञ्चमी विभक्तिन्तम् इदं भवति। कर्मयोगे अत्र सप्तमी विभक्तिः भवति, सप्तमी विभक्तेः एकवचनमिदं भवति। कोऽर्थः कथयति व्याख्याता कर्मयोगे हेतुवाचकात् शब्दात्। निमित्तं नाम हेतुः, सप्तमी वाच्या इत्यर्थः, सप्तमी विभक्तिः भवति इति। उदाहरणानि अग्रे द्रक्ष्यन्ते। चर्मणि द्विपिनं हन्ति इति सरलतया एकम् उदाहरणमादौ एव पश्यामः। चर्मणि द्विपिनं हन्ति, तत्र द्विपी नाम व्याघ्रविशेषः, चर्म अपेक्षितम् अस्ति, अतः तस्य हननं करोति इति भावः। सम्यक्।
ततः तत्र कर्म वर्तते द्विपी, द्विपिन् इति शब्दः नकारान्तः भवति। निमित्तात् कर्मयोगे इत्युक्तं खलु। तर्हि निमित्तं किं वर्तते, हेतुः किं वर्तते, चर्म वर्तते। नाम द्विपी हननीयः, किमर्थं, चर्म अपेक्षितम्, एतदर्थं। द्विपिनः हनने हेतुः चर्म वर्तते। अतः आखेटकाः भवन्ति खलु, प्राणिनः घ्नन्ति, अतः ते तादृशं कर्म कुर्वन्ति। अतः चर्म तत्र वर्तते हेतुवाचकम्, अतः तस्मात् सप्तमी विभक्तिः भवति इति। अन्यानि अपि उदाहरणानि अत्र द्रक्ष्यामः। व्याख्याता यदा एतद्विषये चर्चां करिष्यति तदपि पठिष्यामः। अधुना किं वदन्नस्ति अग्रे तदपि पश्यामः। कथे ननु जाड्येन बद्धः इत्यत्रापि सप्तमी स्यात् इत्यतः आह, नाम जाड्येन बद्धः। निमित्तमिह फलम् इति। निमित्तम् इह फलम् उच्यते, फलमेव इत्यर्थः। कथयति इष्टसाधनता ज्ञानस्य प्रवर्तकतया फलस्यापि हेतुत्वं बोध्यम्। इष्टसाधनता नाम चर्म वर्तते इष्टं, तस्य साधनं किं वर्तते, हननम्, एवं खलु। हननेन एव चर्म लप्स्यते। इष्टसाधनतायाः ज्ञानं यद् वर्तते तत् किं, चर्मनिमित्तं हननं कर्तव्यम् इति ज्ञातवान् सः, यः कोऽपि आखेटकः वर्तते। चर्म प्राप्तव्यं चेत् तस्य हननं कर्तव्यम्, अन्यथा कथं चर्म प्राप्स्यते। प्रवर्तकतया तस्य प्रवर्तकं भवति किं, फलं, फलस्यापि हेतुत्वं बोध्यम्, एवं खलु। चर्मणः प्राप्तिः फलं भवति, अतः हेतुत्वं भवति, फलस्यापि हेतुत्वं भवति इति भावः। निमित्तमिह फलं नाम चर्म एव फलरूपं वर्तते अत्र। कथयति जन्यजनकत्वादिसम्बन्धं व्यावर्तयितुमाह। नाम जन्यजनकत्वादिसम्बन्धः अत्र नास्ति, द्विपी अपि च चर्म यद् वर्तते तयोः मध्ये। यथा षष्ठीशेषे इत्यत्र जन्यजनकतासम्बन्धः पठितः खलु, पितुः पुत्रः, दशरथस्य पुत्रः रामः इत्यादिषु। तादृशसम्बन्धः अत्र नास्ति। आह किमाह, योगः संयोगसमवायात्मक इति मूले उक्तं। कर्मयोगे, निमित्तात् कर्मयोगे, तर्हि योगो नाम कः, योगः नाम संयोगसमवायात्मकः। तत्र उच्यते अयुतसिद्ध्योः सम्बन्धः समवायः इति, एवं खलु। अयुतसिद्ध्योः सम्बन्धविशेषः समवायः भवति। तत्र समवायः नाम प्रकृते योगः नाम सम्बन्धः, सः द्विविधः भवति। अत्र किञ्चित् न्यायशैल्या अवगन्तव्यं भवति। योगो नाम सम्बन्धः, सः द्विविधः, संयोगः समवायश्च। सम्यक्। प्रकृते तु समवायः सम्बन्धः विवक्षितः वर्तते। तदेव साक्षात् कथ्यते योगः संयोगसमवायात्मकः इति। अत्र समवायात्मकः संयोगः विवक्षितः वर्तते खलु। अत्र कथयन्नपि अस्ति अयुतसिद्ध्योः सम्बन्धः समवायः, अयं समवायः नाम अयमेव समवायः अत्र उदाहरणे वर्तते। समवायः नाम अवयवावयवीभावसम्बन्धविशेषः कश्चन समवायसम्बन्धः उच्यते, एवं खलु। तत्र वस्तुतः मूले किमुक्तं, संयोगसमवायात्मकः इति खलु उक्तं वर्तते। परन्तु वस्तुतः संयोगशब्देन अत्र
संयोगसम्बन्धः न विवक्षितः वर्तते। नाम अवयविनोः संयोगविशेषेण कश्चन सम्बन्धविशेषः यः अत्र वर्तते सः समवायसम्बन्धः अत्र वर्तते इति विवक्षितं वर्तते। अवयवः चर्म, अवयवी द्विपी वर्तते। सम्यक्। तत्र व्याख्याता उक्तवान् खलु किम्? अयुत सिद्ध्योः सम्बन्धः। अयुत अपृथक्भावः अयुतः इति भवति। अपृथक्भावः अयुतासिद्धिः वस्तुतः भवति। अतः अयुतसिद्ध्योः नाम अपृथक्भावापन्नयोः अवयवावयविनोः कश्चन सम्बन्धविशेषः अत्र विवक्षितः वर्तते, सः च समवायः वर्तते इति भावः। अन्ययोस्तु संयोगः, अन्ययोस्तु नाम द्रव्ययोः इति भावः। तत्र तथा अवगन्तव्यम्। अन्ययोस्तु नाम अन्ययोस्तु संयोगः नाम अन्ययोस्तु द्रव्ययोः संयोगः इत्युच्यते इति। नाम योगशब्देन अत्र किं वा अवगन्तव्यम् इति ग्रन्थकारेण अत्र उक्तं वर्तते। सम्यक्। इदानीम् उदाहरति किं? चर्मणि द्वीपिनं हन्ति। द्वीपिनम् इति न द्वीपिनं। कोऽर्थः? चर्मार्थं व्याघ्रं हन्ति इत्यर्थः। एवं खलु? चर्म अत्र फलम् अथवा निमित्तं भवति इति। निमित्तमिह फलम् इत्युक्तं खलु। कथयति अत्र द्विपिना कर्मणा चर्मणः समवायः एव। पश्यन्तु, द्विपी यत् कर्म वर्तते तेन चर्मणः समवायः वर्तते, नाम अवयवावयवी भावसम्बन्धः कश्चन वर्तते। अवयवावयविनोः अयुतसिद्धत्वात्, नाम अवयवावयविनोः तदेव अयुतसिद्धिः इत्यस्य अर्थः उक्तः नाम अपृथक्भावसिद्धत्वात् इति। एतदर्थं किञ्चिदत्र नव्यन्यायशैल्या समन्वयनं कर्तव्यं भवति। अग्रे दन्तयोः इति किं कथयति? दन्तयोर्हन्ति कुञ्जरम् इत्यस्ति। कोऽर्थः? दन्तार्थम् इत्यर्थः। दन्ताः अपेक्षिताः, अतः कुञ्जरं। कुञ्जरं नाम गजः। यथा वीरप्पनः धूर्तः करोति स्म खलु, तथा पूर्वमपि जनाः कुर्वन्ति स्म धूर्तः, प्राणिहिंसा। कथयति अत्र कुञ्जरेण कर्मणा दन्तयोः समवायः एव। सम्यक्। यथा चर्मणः द्विपिनश्च गत उदाहरणे दृष्टं। तर्हि प्रकृते तदेव दन्तौ यौ स्तः तौ प्रकृते निमित्तभूतौ वर्तेते, अतः तत्र सप्तमी विभक्तिः भवति। दन्तयोः हन्ति कुञ्जरम्। कथयति केशेष्विति अग्रे केशेषु चमरीं हन्ति इत्यस्ति। चमरी नाम कश्चन गोविशेषः, तस्मिन् दीर्घः केशः भवन्ति। केशार्थमित्यर्थः। केशः नाम चमरी नाम मृगविशेषः इति कथयति। केशः चमरी नाम मृगविशेषः इति व्याख्याता कथयति। तर्हि अत्रापि केशाः निमित्तभूताः सन्ति, अतः कर्मयोगे कर्मचमरी अस्ति एव तत्र। गत उदाहरणे कुञ्जरम् इति कर्म वर्तते, अतः सप्तमी विभक्तिः भवति तत्र कर्मणि। नैव निमित्तात् कर्मयोगे तत्र फलवाचकः निमित्तवाचकः यः शब्दः वर्तते तस्मिन् सप्तमी विभक्तिः इति खलु उक्तं। कर्मयोगे हेतुवाचकात् शब्दात् सप्तमी इति खलु अर्थः दृष्टः। अग्रे सीम्नि पुष्कलो हतः।
पुष्कलको हतः, सीम्नि पुष्कलको हतः इति। नाम सीमार्थं पुष्कलकः नाम मृगविशेषः हतः, तस्य हननं कृतं, तदेव कथ्यते सीमार्थम् इत्यर्थः। तर्हि सीमा अत्र तन्नाम निमित्तभूतः वर्तते। कथयति हेतुतृतीया अत्र प्राप्ता, सर्वत्रापि हेतुतृतीया प्राप्ता, तादर्थ्यचतुर्थ्यपि इति बोध्यं, तादर्थ्यचतुर्थी अपि प्राप्ता, परन्तु निमित्तात् कर्मयोगे सप्तमी एव। हेतुवाचकात् शब्दात् अथवा निमित्तवाचकात् शब्दात् सप्तमी विभक्तिः एव भवति इति भावः। सम्यक्। ततः अग्रे कथयति, नाम एतत् अन्तिमम् उदाहरणं पठितं खलु, सीम्नि पुष्कलको हतः, तस्य उदाहरणस्य स्पष्टीकरणं करोति। सीमा अण्डकोशः इति। अण्डकोशः, सीमा शब्दः अण्डकोशार्थे अपि प्रयुज्यते, तत्र कोशं ददाति। सीमाघट्टस्थितिक्षेत्रेषु अण्डकोशेषु च स्त्रियाम् इति मेदिनी। पुष्कलको गन्धमृगः, पुष्कलको नाम गन्धमृगः, यस्य नाभौ गन्धविशेषः भवति, तत्रापि कोशप्रामाण्यं ददाति। अथ पुष्कलको गन्धमृगे क्षेपणकीलयोः इति मेदिनी। अत्रापि पुष्कलकेन कर्मणा सीम्नः समवायः एव। वानव पुष्कलकः सीम्नि पुष्कलको हतः, हतः इति क्रियया पुष्कलकः अभिहितः वर्तते, अतः तस्मिन् कर्मणि प्रथमा विभक्तिः श्रूयते। निमित्तवाचकं तु यद् वर्तते अथवा हेतुवाचकं यद् वर्तते सीमन् इति शब्दः, तत्र सप्तमी विभक्तिः एतेन वार्तिकेन भवति, अतः समवायसम्बन्धः एव अत्रापि वर्तते इत्युक्तम्। सम्यक्। हरदत्तस्तु अत्र प्रकारान्तरेण व्याख्याति। किम्? हरदत्तस्तु सीमा ग्रामादिमर्यादा। सम्यक्। तस्याः ज्ञानार्थं पुष्कलकः शङ्कुर्हतः, तस्याः ज्ञानार्थं पुष्कलकः, पुष्कलकः नाम शङ्कुः इति अर्थं स्वीकरोति, वस्तुविशेषः। हतः, हतः, हतशब्दस्य अर्थं करोति निखातः इति व्याचष्टा, नाम एवं व्याख्यातवान्। कथयति अत्र पुष्कलकेन कर्मणा सीम्नः संयोगः बोध्यः इति कथयति। क्वचिदत्र प्रकारान्तरेणापि व्याख्यानं कुर्वन्ति। योगः संयोगसमवायात्मकः, नाम संयोगरूपः अपि योगः अत्र गृह्यते, समवायात्मकः अपि अत्र योगशब्देन अर्थः गृह्यते। तर्हि हरदत्तस्य व्याख्यानुरूपम् अत्र संयोगः वर्तते, समवायः नास्ति इति। एवं खलु इति अस्ति कश्चन विशेषः। अपि च क्वचिद् मांसाहारिणां कृते, ये मांसमेव सेवन्ते, तेषां कृते क्वचिद् केषुचित् वैद्यकग्रन्थेषु मृगस्य अण्डकोशस्य भक्षणेन रोगनिवृत्तेः विधानानि अपि सन्ति। क्वचिच्च मृगस्य वा छागस्य वा खुराणां क्वथनं कृत्वा तस्य रसपानस्य करणेनापि रोगनिवृत्तिः जायते इत्यपि विधानानि वैद्यकेषु क्वचित् वर्तते। परन्तु एतत् सर्वं तेभ्यः ये पशुवत्, नाम सिंहादिपशुवत् शाकाहारमेव कर्तुं न शक्नुवन्ति, तादृशाः अपि मानवाः अस्यां लोके सन्ति, पश्यन्तु। अतः शाकाहारिणः ये सन्ति तेषां तु वनस्पतिभिरेव औषधविधानम् अथवा रोगनिदानं वैद्यकशास्त्रेषु उक्तं भवति इति अस्ति विशेषः।
उदाहरणमत्र उक्तम्, अतः तस्य स्वारस्यं किञ्चित् भवतां कृते उक्तं। अन्यथा पुष्कलकाख्यस्य मृगस्य अण्डस्य चर्मणः किं वा करिष्यते भक्षणेन? यद्य मांसाहारी तु किमपि न द्रक्ष्यति, सः तु सर्वं खादति। एतेन च अस्माकं कृते मांसाहारस्य निर्देशः, मांसाहारः कर्तव्यः इति शास्त्रेषु निर्दिष्टं वर्तते इति दुष्टः अर्थः तु न ग्राह्यः। यः मांसमेव भुक्तवान् तद् विना शाकाहारमेव कदापि न करोति, तादृशाय जनाय अपि कैश्चित् जनैः तत्र वैद्यके मांसेनैव निदानानि उक्तानि वर्तन्ते। सः यद्यपि सर्वात्मना अधर्मः पन्थः इत्येव, अधार्मिकः पन्थः इत्येव। न मांसं खादनीयं, न च मांसादिना उपचाराश्रितैः अस्माभिः भाव्यम्। यतोहि कस्यचित् प्राणान् हत्वा मम प्राणाः रक्षणीयाः नायं धर्मः। अस्तु, अग्रे प्रत्युदाहरणं। योगविशेषे इति किं? निमित्तात् कर्मयोगे इति उक्तं खलु। नाम तत्र संयोगसमवायात्मकः सम्बन्धः कश्चन भवेत् इत्युक्तं खलु। तत्र प्रत्युदाह्रियते, वेतनेन धनं लुनाति। अत्र वेतनं भृतिद्रव्यं तदर्थमित्यर्थः। अत्र वेतनस्य लूयमानस्य धान्यस्य च तादर्थ्यमेव सम्बन्धः, न तु संयोगः नापि समवायः इति भावः। संयोगसम्बन्धोऽपि नास्ति, अत्र समवायसम्बन्धोऽपि नास्ति इत्युच्यते। सम्यक्। इति अयं कश्चन विशेषः प्रकृतवार्तिके भवति। उदाहरणैः च अस्माकं स्पष्टता अपि जाता स्यात्। कीदृशः भवति संयोगसम्बन्धः, कीदृशश्च भवति समवायसम्बन्धः, यदि भवद्भिः न्यायशास्त्रं न पठितम् अथवा न्यायशास्त्रस्य मूलभूताः ग्रन्थाः, नव्यन्याये तावत् तर्कसङ्ग्रहादयः ग्रन्थाः यदि न पठिताः, अथवा प्राचीनन्यायः अपि यदि न पठितः, तर्हि उदाहरणेषु यथा चर्मणि एव संयोगः वर्तते, क्षन्तव्यः, द्वीपिनी एव चर्म वर्तते, अतः द्वयोः अवयवावयवी भावाख्यः समवायसम्बन्धः वर्तते। प्रकृते तु वेतनं यद् वर्तते, धान्यं च यद् लूयमानं वर्तते, तयोः तादृशः समवायः नास्ति। पृथक् पृथक् पदार्थद्वयमिदं वर्तते, अतः तत्र संयोगः विवक्ष्यते। हरदत्तेन च यद् उदाहरणमुक्तं तत्रापि संयोगसम्बन्धं पुरस्कृत्य निर्वाहः कृतः व्याख्यात्रा। समीचीनम्। अन्यत्र तु उदाहरणेषु सर्वत्र समवायसम्बन्धः एव तत्र उक्तः इति कश्चन विशेषः। इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। अग्रिमं सूत्रं वर्तते एवं। यस्य च इति कथयति व्याख्याता। मूलं पश्यामश्चेत् यस्य च भावेन भावलक्षणम् इत्यस्ति। अत्र यस्य इति षष्ठ्यन्तं भवति, च इति अव्ययपदं भवति, भावेन इति तृतीयान्तं भवति, भावलक्षणम् इति प्रथमान्तं पदं भवति। सम्यक्। तत्र भावस्य लक्षणं भावलक्षणम्। व्याख्याता कथयति, भावशब्दौ क्रियापर्यायौ इति अभिप्रेत्य व्याचष्टेन। यस्य च भावेन इत्यत्र भावशब्दः, भावेन इत्यत्र मूलशब्दः यः भावः इति, तस्यापि अर्थः क्रिया। भावलक्षणम् इति समस्तपदे भावशब्दः यः, तस्यापि अर्थः क्रिया इति भावः। सम्यक्। व्याचष्टे यस्य क्रियया इति किम् अन्यत् किमपि यद् अनुवर्तते अत्र तदपि चिन्तनीयं। सप्तम्यधिकरणे च इत्यतः सप्तमी इत्यनुवर्तते।
यस्य क्रिययेति सूत्रार्थः द्रष्टव्यः। यस्य क्रियया क्रियान्तरं लक्ष्यते ततः सप्तमी स्यात्। एवं खलु। यस्य क्रियया क्रियान्तरस्य सम्प्राप्तिः भवति ततः सप्तमी विभक्तिः भवति इति। नैव सम्प्राप्तिः इति न, क्रियान्तरं लक्ष्यते, नाम अपरा काचित् क्रिया लक्ष्यते ततः सप्तमी विभक्तिः भवति। अग्रे उच्यते क्रिया च कर्त्राश्रया कर्माश्रया च विवक्षिता वर्तते। तत्र कर्माश्रयम् उदाहरति, कर्माश्रयां क्रियाम् उदाहरति, कर्माश्रयाम् उदाहरति। किं गोष्विति मूले अवलोक्यता। गोषु दुह्यमानासु गतः वा न वा? कथयति देवदत्तः कदा गतः इति प्रश्ने उत्तरमिदम्। अत्र लक्षकत्वसम्बन्धे सप्तमी शेषषष्ठ्यपवादः वा न वा? कोऽर्थः? वर्तमानदोहनविशिष्टाभिः गोभिः ज्ञाप्य गमनवानित्यर्थः। देवदत्तः कदा गतः इति केनचन पृच्छते तर्हि गावः यदा दुह्यमानाः आसन् तदा गतवान्, तदा गतः एषः। यस्य क्रियया क्रियान्तरं लक्ष्यते, नाम गोदोहनक्रियया प्रकृते देवदत्तस्य गमनक्रिया लक्ष्यते। अतः यस्य क्रियया, कस्य क्रियया? गवां क्रियया। अतः गोशब्दात् अत्र, अपि च गोशब्दार्थे विशेषणपदं च यत्र शानजन्तं प्रीक्तं वर्तते तत्र च उभयत्र सप्तमी विभक्तिः भवति इति भावः। कथयति अत्र गोदोहनक्रियायाः साक्षात् लक्षकता। गोदोहनक्रियायाः क्रियान्तरस्य, नाम अन्यत् क्रिया या वर्तते, अन्या काचित् क्रिया वर्तते, तस्याः साक्षात् तया लक्षकता भवति। गवान् तु तदाश्रयतया। गावः याः वर्तन्ते ताः गोदोहनक्रियायाः आश्रयतया तत्र कर्मरूपाः गृह्यन्ते इति भावः। कथयति ततश्च गोदोहनदशायां गतः इत्युत्तरं पर्यवस्यति। दुग्धासु गतः इत्यत्र तु अतीतदोहनविशिष्टाभिः गोभिः ज्ञाप्यमानगमनवान् इत्यर्थः। गोदोहोत्तरकाले गतः इति फलितम्। कर्तृगतक्रियायास्तु प्रकृते इदम् उदाहरणं यदस्माभिः दृष्टं तदुदाहरणं कर्माश्रयां, नाम कर्मगतक्रियाम् क्रियां पुरस्कृत्य उदाहृतं। सम्यक्। कर्मरूपाः च अत्र गावः सन्ति, एवं खलु? यतोहि तासां दोहनं क्रियते। अधुना कथयति अग्रे कर्तृगतक्रियायास्तु ब्राह्मणेषु अधियानेषु गतः इति उदाहर्यम्। कर्मगतक्रियायाः उदाहरणमेव मूले प्रदत्तं वर्तते। ब्राह्मणेषु अधियानेषु गतः इति तु नाम अध्ययनक्रियायाः कर्तारः ब्राह्मणाः वर्तन्ते। गते उदाहरणे दोहनक्रियायाः कर्त्र्यः गावः नासन्। गावः दोहनक्रियायाः कर्ता तु कश्चन अन्यः गोपादिः भवति, एवं खलु? अत्र तु ब्राह्मणः एव तत्र अध्ययनक्रियायाः कर्तारः वर्तन्ते। अतः कर्तृगतक्रियायास्तु ब्राह्मणेषु अधियानेषु गतः इति उदाहर्यं, नाम एवम् उदाहरणं तत्र अवगन्तव्यम्। अत्र यत् अवश्यं पुनः पुनः लक्ष्यज्ञापकं तदेव न लक्षणं, किन्तु सकृत् ज्ञापकमपि। यथा यं कमण्डलुपाणिं भवान् अद्राक्षीत् सः छात्रः इति, एवं खलु? यद्यपि सकृत् असौ कमण्डलुपाणिर्दृष्टः, एकवारमेव कमण्डलुपाणिः दृष्टः, तथापि तस्य कमण्डलुः लक्षणं भवत्येव इति प्रकृतसूत्रभाष्ये स्पष्टम्, एवं खलु?
उदिते आदित्ये जुहोति इत्यत्र तु सामीपिकम् अधिकरणत्वम् एव सप्तम्यर्थः। उदितादित्यसमीपकालः इत्यर्थः। उदितस्य आदित्यस्य समीपकालः, समीपकाले जुहोति नाम यज्ञं करोति इति भावः। कथयति आदित्य उदयोत्तरसमीपकाले इति पर्यवसन्नार्थम् इति अर्थः अत्र विस्तरेण उक्तः। उपरागे स्नायात्, तत्र उपरागः नाम राहुग्रस्तश्चन्द्रः सूर्यः वा इति कोशादिषु उच्यते। स्नायात् नाम तदा स्नानं कुर्यात्, ग्रहणादिसमये प्रायः। इत्यत्र तु उपरागशब्देन उपरागाश्रयकालः लक्ष्यते इति अधिकरणसप्तम्येव इति अन्यत्र विस्तरः। नाम केचन प्रयोगाः उद्ग्रन्थे कृताः अथवा अन्ये दृश्यन्ते ये प्रयोगाः तत्र यस्य च भावेन भावलक्षणम् इति वा अथवा तत्र प्रकारान्तरेण नाम सामीपिकम् औपश्लेषिकम् आदाय सप्तमी वक्तव्या वा इति काचित् चर्चा कृता वर्तते। अत्र मूले न कृता, अन्यत्र कृता वर्तते। समीचीनम् इति अस्य कानिचन उदाहरणानि, नाम उदाहरणद्वयं दृष्टम् एतावता। अग्रे कश्चन विशेषः उच्यते मूले, तस्य व्याख्यानम् एतेन न कृतं वर्तते, तत्त्वबोधिनीकारेण तु कृतं वर्तते। नाम इतः आरभ्य पश्यन्तु मूले अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च इत्युक्तं खलु। अस्य व्याख्यानं बालमनोरमा कृता न कृतं वर्तते, तत्र तत्त्वबोधिनीकारेण कृतं वर्तते। अस्तु, इदं वचनं वा वार्तिकं वा तत्त्वबोधिनीमेव पश्यामः। आदौ मूले पश्यामः। अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये च। कोऽर्थः? तत्त्वबोधिनीकारः कथयति यस्यां क्रियायां ये उच्चारिताः ते अर्थाः, ते अर्हाः। अर्हाः के इति उच्यमानं वर्तते। सामान्येन श्रोतव्यं, विशेषेण तु तत्र नाम उदाहरणेषु स्पष्टी भविष्यति। यस्यां क्रियायां ये उचिताः, उच्चारिताः इति न, उचिताः ते अर्हाः, तेषां कर्तृत्वे विवक्षिते सति तत्र सप्तमी वाच्या। सम्यक्। तथा यस्यां क्रियायां येषां कर्तृत्वम् अनुचितं तेषाम् अकर्तृत्वे विवक्षिते च सप्तमी वाच्या। तथा तद्वैपरीत्ये इत्यस्य अर्थः मूले उक्तं खलु, तद्वैपरीत्ये च। तद्वैपरीत्ये येषां कर्मत्वम् उचितं तेषां कर्तृत्वे, येषां तु नोचितं तेषां कर्तृत्वे च सप्तमी वाच्या इत्यर्थः। तर्हि चतुर्विधः अर्थः अस्य वचनस्य अस्माकं पुरतः आगतः वर्तते। क्रमशः तत्र उदाहरणानि द्रष्टव्यानि। तत्र कथयति आद्यमुदाहरति। तर्हि प्रथमः अर्थः कः दृष्टः? नाम ये अर्हाः वर्तन्ते तेषां कर्तृत्वे विवक्षिते सति सप्तमी विभक्तिः वक्तव्या इत्युक्तं खलु। तस्य एतादृशस्य प्रथमस्य अर्थस्य उदाहरणं कथयति सत्सु तरत्सु इति। मूले पश्यन्तु। सत्सु तरत्सु असन्तः आसते इति कथयति। सन्तः हि अत्र तरणक्रियार्थाः कर्तारश्च, क्रियार्हाः कर्तारश्च। नाम भवसागरात् अथवा भवसागरे सन्तः ये भवन्ति ते तरन्ति। नाम भवसागरं तीर्त्वा पारं गच्छन्ति इति भावः। असन्तः तु तिष्ठन्ति, असज्जनाः दुर्जनाः ये वर्तन्ते, पापिनः, ते तु अस्मिन्नेव मर्त्यलोके पुनः पुनः आगच्छन्ति इति भावः। तर्हि अत्र अर्हाः, तरणक्रियायै अर्हाः के वर्तन्ते? सन्तः वर्तन्ते इति भावः। तरणक्रियायाः कर्तृरूपाश्च ते वर्तन्ते, अतः तत्र विभक्तिः सप्तमी भवति। अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्वैपरीत्ये इति वचनेन इति भावः।
एतद् वार्तिकत्वेन वा भाष्यवचनत्वेन वा पठितमिति भाष्यं द्रष्टव्यं सकृत्। अस्तु, द्वितीयम् उदाहरति। द्वितीयः अर्थः कः दृष्टः? तत्र उक्तं पश्यन्तु। प्रथमतया तु उक्तं तेषां कर्तृत्वे विवक्षिते सति तत्र सप्तमी वाच्या इत्युक्तं खलु। अग्रे उक्तं यस्यां क्रियायां येषां कर्तृत्वम् अनुचितं तेषाम् अकर्तृत्वे विवक्षिते सप्तमी च वाच्या इति द्वितीयः अर्थः। तस्य उदाहरणं कथयति। असत्सु तिष्ठत्सु, मूले अवलोक्यताम्, असत्सु तिष्ठत्सु सन्तस्तरन्ति। असत्सु तिष्ठत्सु सन्तस्तरन्ति, विषयः समानः एव। सत्सु तरत्सु असन्तः आसते, असत्सु तिष्ठत्सु सन्तस्तरन्ति कथयति तत्त्वबोधिनीकारः कथयति। अत्र तरणक्रियायां असतां नाम ये असज्जनः वर्तन्ते तेषाम् अनर्हत्वम् अकर्तृत्वं च तिष्ठत्सु इत्यनेन प्रतीयते, अतः तत्र सप्तमी। अतः असत्सु तिष्ठत्सु इति सप्तमी भवति। सन्तस्तरन्ति, असत्सु अर्थात् असज्जनेषु इति भावः। तिष्ठतु नाम ते स्थिताः यदा भवन्ति, ते तु स्थिताः भवन्ति परन्तु सज्जनाः तु तरन्ति भवसागरात् इति भावः। इदानीं तृतीयः अर्थः कः पठितः? तद्वैपरीत्ये प्रथमम् उदाहरति। कः अर्थः? ते तद्वैपरीत्ये येषां कर्तृत्वम् उचितं तेषाम् अकर्तृत्वे, येषां तु नोचितं तेषां कर्तृत्वे इति चतुर्थः च अर्थः। तत्र तृतीयः यः अर्थः अस्ति तत्र उदाहरति। किं? सत्सु तिष्ठत्सु, सत्सु तिष्ठत्सु असन्तस्तरन्ति, एवं खलु? कदाचिदेवमपि भवति लोके, पश्यामः वयं। सन्तः ये भवन्ति ते तु स्थिताः भवन्ति, क्लेशे वा दुःखे वा नैर्धन्ये वा, परन्तु धूर्ताः दुष्टाः ये भवन्ति ते प्रकारान्तरेण वा कपटादिना वा तत्र सर्वविधसौकर्यजीवनं कुर्वन्ति। नाम तेषां तद् ऐहलौकिकं तरणं, न तु पारलौकिकं तरणम् इति समन्वयं कर्तव्यम्। अस्तु, तर्हि अत्र तद् कोऽर्थः उक्तः? नाम ये तद्वैपरीत्ये अर्थात् येषां कर्तृत्वम् उचितं तेषां कर्तृत्वे, येषां कर्तृत्वम् अनुचितम्, अत्र अनुचितम् अस्ति, तेषां कर्तृत्वम् अनुचितं वर्तते तरणक्रियायां। कथयति अकर्तृत्वे, तर्हि तत्र सप्तमी विभक्तिः भवति। तेषां कर्तृत्वं नास्ति, सतां कर्तृत्वम् अधुना वर्तते, अतः तत्र सप्तमी विभक्तिः भवति। कथयति सतां हि तरणम् उचितं व्याख्या तेषां च अकर्तृत्वं तिष्ठत्सु इत्यनेन द्योत्यते। द्वितीयम् उदाहरति। किम्? असत्सु तरत्सु इति, मूले पश्यन्तु, असत्सु तरत्सु सन्तस्तिष्ठन्ति इत्यस्ति। कथयति असतां हि तरणम् अनुचितं तेषां च कर्तृत्वं तरत्सु इत्यनेन गम्यते इति। कथयति अग्रे तत्त्वबोधिनीकारः। यद्यपि इदं यस्य च भावेन भावलक्षणम् इत्येव सिद्धं तथापि लक्ष्यलक्षणभावविवक्षायां सप्तम्यर्थम् इदम् इति कैयटादयः तत्त्वतस्तु व्यर्थमेव इदम् इत्यन्ये। नाम अन्ये केचन कथयन्ति नाम एतत् सर्वं व्यर्थमस्ति भोः, यस्य च भावेन भावलक्षणम् इत्यनेनैव एतत् सर्वमपि सिद्धं भवति इति कथयति। सम्यक्, किमपि नास्ति, तद् वार्तिकस्य अर्थः, वार्तिकस्य अथवा अस्य वचनस्य योऽयमर्थः उक्तः सः स्फुटतया यदि स्पष्टः वर्तते, वैपरीत्येन कथम् अर्थवैपरीत्यं जायते तस्य च उदाहरणेन समन्वयनं कर्तव्यं, विभक्तिविधानं कर्तव्यं, तावदेव इत्येव वर्तते। समीचीनम् इति एतावान् विशेषः कश्चन यस्य च भावेन भावलक्षणम् इत्यस्मिन् सूत्रे एतद् वचनसहितः वर्तते। इतः अग्रे सूत्रं वर्तते षष्ठी चानादरे। तत्तु सूत्रम् अस्माभिः अग्रिमे पाठे पठिष्यते। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंहृतिं प्रति नीयते। मङ्गलं कुर्मः।
मुनित्रयन्नमस्कृत्य दूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र कारकप्रकरणस्य अस्माकं क्रमे एषः तत्र 37 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवतु।